चंद्राय जनगराज मनोहराय महाकामेश्वराय महितमङ्गलम् रामचन्द्राय जनगराज मनोहराय महाकामेश्वराय महितमङ्गलम् कोसलेशाय मन्दहासदासभूषणाय वासवादि विनुत सर्वरदमङ्गलम् कोसलेशाय मन्दहासदासभूषणाय वासवादि विनुत सर्वरदमङ्गलम् चारु कुङ्कुमोपेत चन्दनानु चर्चिताय हारकटकशोभिताय भूरिमङ्गलम् चारु कुङ्कुमोपेत चन्दनानु चर्चिताय हारकटकशोभिताय भूरिमङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदृशदेहाय चारुमङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदृशदेहाय चारुमङ्गलम् देवकीपुत्राय देवदेवोत्तमाय शापजातगुरुवराय भव्यमङ्गलम् देवकीपुत्राय देवदेवोत्तमाय शापजातगुरुवराय भव्यमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्राननाय अण्डजातवाहनाय अखिलमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्राननाय जातजातवाहनाय अखिलमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय शुभगमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्तकामिताय शुभगमङ्गलम् रामदासप्रियहृदय तामरसनिवासाय स्वामि भद्रगिरिवराय सर्वमङ्गलम् रामदासप्रियहृदय तामरसनिवासाय स्वामि भद्रगिरिवराय सर्वमङ्गलम् रामचन्द्राय जनगराज मनोहराय महाकामेश्वराय महितमङ्गलम् रामचन्द्राय जनगराज मनोहराय महाकामेश्वराय रामचन्द्राय जनगराज मनोहराय महाकामेश्वराय महितमङ्गलम् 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 థ్యాంక్ యూ వెరీ మచ్. అండ్ ఒక్కసారి పిల్లలు స్టేజ్ మీద ఉన్న పిల్లలందరికీ గట్టిగా చెప్పట్లండి. అంతే గట్టిగా వాళ్ళని ఎంకరేజ్ చేస్తున్న పేరెంట్స్కి